इति अमुं विषयं तथा च एतद्द्वारा चित्तशुद्धिं सम्प्राप्य ज्ञाननिष्ठापि सम्पादनीया इति श्रीमच्छङ्करभगवत्पादाचार्याः तेषां भाष्येषु बहुत्र समबोधयन् सर्वानपि तैः भाष्यकारैः प्रतिष्ठापितेषु चतुर्षु आम्नायपीठेषु दक्षिणस्यां दिशि इदं शृङ्गगिरिशारदापीठं चकास्ति। अस्याश्च 12तमाः अधिपतयः श्रीमद्विद्यारण्यश्रीचरणाः विजयनगरप्रतिष्ठां पञ्चदशादिग्रन्थप्रणयनं च विहाय विशिष्य सर्वस्यापि वेदस्य भाष्यं प्रणिन्युः। तत्रत्यान् विचारान् आदाय गतदिनत्रये इदं श्रौतमहासम्मेलनं प्रवृत्तं श्रीचरणानां प्रत्यक्ष आध्यक्ष्ये। अत्र च समागतेभ्यः सर्वेभ्योऽपि वेदमूर्तिभ्यः अत्र हार्दान् धन्यवादांश्च व्याहरामि। अस्मिंश्च सन्दर्भे अस्मान् सर्वानपि अनुगृह्य अनुग्रहभाषणं प्रदास्यन्तु इति श्रीचरणानां पुरतः प्रणामपुरस्सरं सम्प्रार्थये।